ॐ ऐं ह्रीं श्रीं श्रीललितासहस्रनामस्तोत्रं न्यासः। अस्य श्रीललितासहस्रनामस्तोत्रमालमन्त्रस्य वशिन्यादि वाग्देवता ऋषयः अनुष्टुप् छन्दः श्रीललिता परमेश्वरी देवता श्रीमद्वाग्भवाकूटेति बीजं मध्यकूटेति शक्तिः शक्तिकूटेति कीलकं श्रीललिता महात्रिपुरसुन्दरी प्रसादसिद्धिद्वारा चिन्तितफलवाप्त्यर्थे जपे विनियोगः। ध्यानं सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मैखै अहमित्येव विभावये भवानीं। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमम्भां पीतवस्त्रां करकलितलसद्धेमपद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयधां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं साकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सशरचापपाशाङ्कुशाम् आशेषजनमोहिनीमरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम्। अथ श्रीललितासहस्रनामस्तोत्रम्। ॐ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहु समन्विता रागस्वरूपा पाषाढ्या क्रोधकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणा प्रभापूरा मज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागा सौगन्धिका लसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटिर्मण्डिता अष्टमी चन्द्रविभ्राजा दलिकस्थला शोभिता मुखाचन्द्रा कलङ्काभा मृगानाभिविशेषका वदनस्मरा माङ्गल्या गृहातोरणा चिल्लिका वक्त्रलक्ष्मी परिवाहा चलन्नाभलोचना नवा चम्पकपुष्पाभा नासादण्डविराजिता ताराकान्तितिरस्कारी नासाभरणभासुरा कदम्बमञ्जरी क्लृप्ता कर्णपूरमनोहरा ताटाङ्कयुगलीभूता तपोनोडुपमण्डला पद्मरागा शिलादर्शा परिभावी कपोलभूः नवविद्रुमिम्बश्रीनक्कारीतनच्छदा शुद्धविद्याङ्कुराकारा द्विजापङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदा समाकर्षी दिगन्तरा निजसल्लापा माधुर्या विनिर्भासित कच्छपी मन्दस्मिता प्रभापुरा मज्जत्कामेशमानसा अनाकलिता सादृश्या चिबुकश्रीविराजिता कामेशबद्धा माङ्गल्यसूत्रा शोभिता कन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताका लोलमुक्ता फलान्विता कामेश्वरा प्रेमरत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमाली लता फलाकुचद्वयी लक्ष्यरोमालताधारता समुन्नीया मध्यमा स्तनाभारादलन्मध्या पट्टबन्धावलित्रया अरुणारुणा कौसुम्भा वस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्या रशनादामभूषिता कामेशज्ञाता सौभाग्यमार्दवोरुद्वयान्विता माणिक्यमुकुटाकारा जानुद्वयविराजिता इन्द्रगोपा परिक्षिप्ता स्मरातूणाभजङ्घिका गूढगुल्फा कूर्मपृष्ठा जयिष्णुप्रपदान्विता नखादिधिति सञ्छन्ना नमज्जना तमोगुणा पदद्वया प्रभाजाला पराकृता सरोरुहा। सिञ्जाना मणिमञ्जीरा मण्डिता श्रीपदाम्बुजा मराली मन्दगमना महालावण्यशेवधिः सर्वारुणानवध्याङ्गी सर्वाभरणभूषिता शिवा कामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुमध्या शृङ्गस्था श्रीमन्नगरा नायिका चिन्तामणि गृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसंघाता तुयामानात्मवैभवा भण्डासुरावधोद्युक्ता शक्तिसेना समन्विता सम्पत्करी समारूढा सिन्धूरा व्रजसेविता अश्वारूढाधिष्ठताश्वा कोटिकोटिभिरावृता चक्रराजारथारूढा सर्वायुधा परिष्कृता गेयचक्रारथारूढा मन्त्रिणी परिसेविता किरीचक्रारथारूढा दण्डनाथा पुरस्कृता ज्वालामालिनिका क्षिप्ता हुन्नी प्राकारमध्यगा भण्डसैन्यावधोद्युक्ता शक्तिविक्रमहर्षिता नित्या पराक्रमाटोपा निरीक्षणा समुत्सुका भण्डपुत्रावध्योद्युक्ता बाला विक्रमानन्दिनी भण्डपुत्रावध्योद्युक्ता बालविक्रमानन्दिता मन्त्रिण्यम्बा विरचिता विशङ्गावधतोषिता विशुक्रा प्राणहरणा वाराही वीर्यनन्दिता कामेश्वरा मुखालोका कल्पिता श्रीगणेश्वरा महागणेशा निर्भिन्ना विघ्नयन्त्रा प्रहर्षिता भण्डासुरेन्द्रा निर्मुक्ता शस्त्रप्रत्यस्त्रवर्षिणी कराङ्गुलीनखोत्पन्ना नारायणदशाकृतिः महापाशुपतास्त्राग्नि निर्दग्धासुरसैनिका कामेश्वरास्त्रा निर्दग्धा सभण्डासुरशून्यका ब्रह्मोपेन्द्रा महेन्द्रादि देवसंस्तुता वैभवा हरनेत्राग्नि संदग्धा कामसञ्जीवनौषधिः श्रीमद्वाग्भवा कूटैकस्वरूपा मुखपङ्कजा कण्ठादः कटिपर्यन्ता मध्यकूटा स्वरूपिणी शक्तिकूटैकतापन्ना कट्यधोभागधारिणी मूलमन्त्रात्मिका मूलकूटत्रया कलेबरा कुलामृतैका रसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समायाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपुरान्तरुदिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी तडिल्लता समरुचिः षट्चक्रोपरि संस्थिता महाशक्तिः कुण्डलिनी बिसातन्तुतनीयसी भवानी भवनागम्या भवारण्या कुठारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरावध्या निरन्तरा निष्कारणा निष्कलङ्का निरुपधिर्निरीश्वरा निरागा रागमथनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममता हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निःसंशया संशयघ्नी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिकुरा निरापाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःसहन्त्री सुखप्रदा दुष्टदूरा दुराचारशमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रास्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया। महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महाताण्डवसाक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचरा जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मरागसमप्रभा पञ्चप्रेतासनासीना पञ्चब्रह्मास्वरूपिणी चिन्मयी परमानन्दा विज्ञानाघनरूपिणी ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता विश्वरूपा जागरणी स्वपन्ती तयसात्मिका सुप्ता प्राज्ञात्मिका तूर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदाशिवानुग्रहदा पंचकृत्या परायणा भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभा सहोदरी उन्मेषा निमिषोत्पन्न विपन्न भुवनावली सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् आब्रह्मकीटजननी वर्णाश्रमविधायिनी निजज्ञारूपा निगमा पुण्या पुण्यफलप्रदा श्रुतिसीमन्ता सिन्दूरी कुतापादाब्जधूलिका सकलागमा सन्दोहा शक्तिसम्पुटा मौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिधना हरिब्रह्मेन्द्रसेविता नारायणी नादरूपा नामरूपा विवर्जिता ह्रीङ्कारी ह्रीमती हृद्या हृयोपदेया वर्जिता राजा राजार्चिता राज्ञी रम्या राजीवलोचना रञ्जनी रमणी रस्या रणत्किङ्किणी मेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा काम्य कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगती कन्दा करुणा रससागरा कलावती कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदव्यूहला विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धि विनिर्मुक्ता क्षेत्रपाला समर्चिता विजया विमला वन्ध्या वन्दारु जनवत्सला वाग्वादिनी वामकेशी वह्नि मण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संवृता शेषपाषाण्डा सदाचारा प्रवर्तिका तापत्रयाग्नि सन्तप्ता समल्लादनचन्द्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा चितिस्तत्पद्लक्ष्यार्था चिदेकरस्वरूपिणी स्वात्मानन्दालवीभूता ब्रह्मध्यानन्दसन्ततिः परा प्रचक्तिरूपा पश्यन्ति परदेवता मध्यमा वैखारीरूपा भक्तमानसहंसिका कामेश्वरा प्राणनाडी कृतज्ञा कामपूजिता शृङ्गारा रससम्पूर्णा जया जालान्धरस्थिता वड्याणपीठनिलया बिन्दुमण्डलावासिनी रहो यागक्रमाराध्या रहस्तर्पणतर्पिता सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता शाङ्गुण्या परिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणा सुखदायिनी नित्या षोडशिकारूपा श्रीकण्ठार्धा शरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्तव्यक्तस्वरूपिणी व्यापिनी विधाकारा विद्या विद्यास्वरूपिणी महाकामेशनयना कुमुदल्लादकौमुदी भक्तार्दा तमोभेदा भानुमद्भानुसन्ततिः शिवादूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृतिः सन्ध्या द्विजवृन्दानिषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निःसीमा महिमा नित्ययौवना मदशालिनी मदघूर्णिता रक्ताक्षी मदापाटलगण्डभूः चन्दनद्रवा दिग्धाङ्गी चाम्पेय कुसुमप्रिया कुशला कोमलाकारा कुरुकुल्लाकुलेश्वरी कुलाकुण्डालया कौलमार्गतत्परा सेविता कुमारा गणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्तिः स्वतिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलाया चलवासिनी सुमुखी नलिनी सुभ्रूः शोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रा निलया रक्तवर्णा त्रिलोचना खट्वाङ्गदी प्रहरणा वदानैका समन्विता पायसान्नप्रिया त्वक्स्था पशुलोकाभयङ्करी अमृतादि महाशक्ति संवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामाभावदनद्वया दंष्ट्रोज्ज्वलाक्षमालादि धररुधिरसंस्थिता कालरात्र्यादिशक्त्यौघावृता स्निग्धौधनप्रिया महावीरेन्द्रवरदा राकिण्यम्बा स्वरूपिणी मणिपुराब्जनिलया वदनत्रया संयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुडान्नप्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी स्वादिष्टनाम्बुजगता चतुर्वक्त्रा मनोहरा शूलाध्यायुधा संपन्ना पीतवर्णातिगर्विता मेदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनीरूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थि संस्थिता अंकुशादि प्रहरणा वरादादि निषेविता मुग्धौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्ति समन्विता हरिद्रान्नैकरसिका हाकिनी रूपधारिणी सहस्रदला पद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्ला संस्थिता सर्वतोमुखी सर्वौदना प्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा सुधामतिर्मेधा श्रुतिः स्मृतिरनुत्तमा पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणा कीर्तना पुलोमुजार्चिता बन्धमोचिनी बन्धुरालका विमर्शरूपिणी विद्या व्यादादि जगत्प्रसूः सर्वव्याधि प्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायिनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरिता मुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्यमृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादि वासनालभ्या महाप्रलया साक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनारूपिणी माध्वीपानालसा मत्तमातृका वर्णरूपिणी महाकैलासनिलया मृडाला मृदुदोर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षा किङ्करीभूता कमलाकोटिसेविता शिरस्थिता चन्द्रनिभा भालस्थेन्द्रधनुप्रभा हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलिता दीर्घाक्षी दराहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः देवेशी दण्डनीतिस्था दहाराकाशरूपिणी प्रतिपन्मुख्या राकान्ता तिथिमण्डला पूजिता कलात्मिका कलानाथा काव्यालापा विनोदिनी सचामरा रमावाणी सव्यदक्षिणा सेविता आदिशक्तिरमे आत्मा परमा पवनाकृतिः। अनेककोटिब्रह्माण्डजननी दिव्यविग्रह। क्लीङ्कारी केवला गुह्या कैवल्यापददायिनी त्रिपुरा त्रिजगद्वन्ध्या त्रिमूर्तिस्त्रिदशेश्वरी त्रयाक्षरी दिव्यगन्धाढ्या सिन्दूरा तिलकाञ्चिता उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वाग्धीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा सर्ववेदान्तसंवेद्या सत्यानन्दा स्वरूपिणी लोपमुद्रार्चिता लीलक्लृप्ता ब्रह्माण्डमण्डला अदृश्या दृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदा सद्रूपा धारिणी अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता अन्नदा वसुदा रुद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्रह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भावा विवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजा राजेश्वरी राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपीठा निवेशिता निजाश्रिता राज्यलक्ष्मीः कोशनाथा चतुरंगा बलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरा मेखला दीक्षिता दैत्यशमनी सर्वलोकावशङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दारूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपधि विनिर्मुक्ता सदा शिवा पतिव्रता संप्रदायेश्वरी साध्वी गुरुमण्डलारूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणाम्बा गुह्यकाराध्या कोमलांगी गुरुप्रिया स्वतंत्रा सर्वतंत्रेशी दक्षिणामूर्तिरूपिणी सनाकादि समाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायणा प्रीतानन्दिविद्यानटेश्वरी मिथ्या जगदाधिष्ठना मुक्तिदा मुक्तिरूपिणी लास्यप्रियालयकरी लज्जारम्भादिवन्दिता भवादावा सुधावृष्टिः पापारण्यादवानला दौर्भाग्यतुलवातुला जराध्वान्ता रविप्रभा भाग्याब्धि चंद्रिका भक्तचित्तकेकी घना घना रोगपर्वता दम्भोलिर्मृत्युदारुकुठारिका महेश्वरी महाकाली महाग्रासा महाशना अपर्णा चंडिका चंडमुंडा सुरनिषोदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्रयंबका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पा निभाकृतिः ओजोवती धुतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुराधर्षा पाटली कुसुमप्रिया महती मेरुनिलया मंदारा कुसुमप्रिया वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्तांड भैरवाराध्या मंत्रिण्यस्थराजधूः त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा सत्यज्ञानानन्दरूपा सामरस्या परायणा कपर्दिनी कलामाला कामधुः कामरूपिणी कलानिधि काव्यकला रसज्ञा रसशेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योतिः परन्धाम परामाणुः परात्परा पाशहस्ता पाशहन्त्री परामन्त्रा विभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनि मानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणी ब्रह्मजननी ब्रह्मरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पंचशक्तिपीठरूपिणी विशृंखला विक्तस्था वीरमाता वियत्प्रसूः मुकुंदा मुक्तिनिलया मूलविग्रहारूपिणी भावज्ञा भावरोगाग्नि भवचक्र प्रवर्तिनी। छन्दस्सारा शास्त्रसारा मन्त्रसारा तुलोदरी उदारकीर्तिरुद्दामवैभवा वर्णरूपिणी जन्म मृत्यु जरा तप्ता जना विश्रान्तिदायिनी सर्वोपनिषदुद्घुष्ठा शान्त्यातीता कलात्मिका गंभीरा गगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्था विग्रहा कार्याकारणा निर्मुक्ता कामकेली तरंगिता कनत्कनकताटङ्कालीला विग्रहा धारिणी अजाक्षया विनिर्मुक्ता मुग्धक्षिप्रा प्रसादिनी अंतर्मुखा समाराध्या बहिर्मुखा सुदुर्लभा। त्रयी त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधाश्रुतिः संसारपङ्का निर्मग्ना समुद्धरणा पण्डिता यज्ञप्रिया यज्ञकर्त्री यजमाना स्वरूपिणी धर्माधारा धनाध्यक्षा धनाधान्या विवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणाकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिनिलया कूटस्था कुलरूपिणी वीरगोष्ठिप्रिया वीरा नैष्कर्म्या नादरूपिणी विज्ञानकलना कन्या विदग्धा बैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्था स्वरूपिणी सामगानप्रिया सौम्या सदाशिवा कुटुम्बिनी सव्यापसव्या मार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरा समर्चिता चैतन्यार्घ्या समाराध्या चैतन्या कुसुमप्रिया सदोदिता सदा तुष्टा तरुणादित्या पाटला दक्षिणा दक्षिणाराध्या दरस्मेरा मुखाम्बुजा कौलिनी केवलानर्घ्या कैवल्या पददायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुता वैभवा मनस्विनी मानवती महेशी मंगलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पंचयज्ञप्रिया पंचप्रेता मंचाधीशायिनी पंचमी पंचभूतेशी पंचसंख्योपाचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शंभुमोहिनी धरा धरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमत्मिका बंधूका कुसुमप्रख्या बाला लीला विनोदिनी सुमंगली सुखकरी सुवेषाढ्या सुवासिनी सुवासिन्यर्चना प्रीतशोभना शुद्धमानसा बिंदुतर्पणा संतुष्टा पूर्वजा त्रिपुरांबिका दशामुद्रा समाराध्या त्रिपुराश्रीवशंकरी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेया स्वरूपिणी योनिमुद्रा त्रिखंडेशी त्रिगुणांबा त्रिकोणगा अनघाद्भुतचारित्रा वंचितार्थप्रदायिनी अभ्यासातिशयज्ञाता षडध्वातीता रूपिणी अव्याजकरुणामूर्तिरज्ञानाध्वान्तदीपिका आबालगोपविदिता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवा शक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नानां सहस्रकं जगुः इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीवगस्त्यसंवादे श्रीललितासहस्रनामस्तोत्रकथनं सम्पूर्णम्। कृष्ण।